सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चित् चोरः आसीत्। तस्य नाम सञ्जीवः। सः एकदा चौर्यकरणसमये प्रतिरोधं कुर्वन्तं कञ्चित् जनं मारितवान्। तदा एव तत्र आगताः आरक्षकभटाः तं चोरं गृहीतवन्तः। ततः तं न्यायाधीशस्य समीपं नीतवन्तः। न्यायाधीशः तस्य विचारणं कृत्वा उक्तवान्, भवान् घोरम् अपराधं कृतवान् अस्ति, अतः भवते मृत्युदण्डनं दीयते। भवता एतस्मिन् विषये किमपि वक्तव्यम् अस्ति चेत् वदतु इति। तदा सञ्जीवः उक्तवान्, श्रीमन्, यदि दण्डनं दीयते तर्हि मह्यं न, अपि तु मम मात्रे दीयताम्। यतोहि अहं यदा चौर्यं कृत्वा आगच्छामि स्म तदा कदापि सा मां न तज्जितवती, अपि तु प्रोत्साहनमेव करोति स्म। तेन चौर्यं पापकरम् इति भावना अपि न उत्पन्ना मम मनसि इति। न्यायाधीशः भटान् आदिष्टवान्, एतस्य मातरम् आनयन्तु इति। माता आगता। न्यायाधीशः ताम् उक्तवान्, अत्र भवत्याः दोषः अस्ति, अतः भवत्यै दण्डनं दीयते इति। सा माता उक्तवती, श्रीमन्, मम दोषः नास्ति, मम पतिः मद्यपः अस्ति। यदि अहं तस्मै मद्यं पातुं धनं न ददामि तर्हि सः मां पीडयति, अतः पुत्रेण आनीतं धनं तस्मै ददामि स्म अहम्। अत्र दोषी मम पतिः, सः एव दण्डनीयः इति। न्यायाधीशेन सञ्जीवस्य पिता आहूतः। सः तम् उक्तवान्, अत्र भवतः दोषः अस्ति, भवानेव दण्डनार्हः इति। तदा सञ्जीवस्य पिता उक्तवान्, मम दोषः नास्ति, मम पिता बाल्यकाले एव मां त्यक्त्वा कारागृहं गतवान्। अनाथः अहं मार्गदर्शनस्य अभावेन मद्यस्य दासः अभवम्, अतः अत्र मम पिता एव दोषी, सः एव दण्डनीयः इति। सञ्जीवस्य पितामहः कारागृहतः आनायितः। उक्तः च, भवतः कारणात् एव एतत् सर्वं प्रवृत्तम्, अतः भवानेव दण्डनस्य अधिकारी इति। तदा सः वृद्धः वदति, अत्र मम दोषः नास्ति। 40 वर्षेभ्यः पूर्वं केचन आतङ्कवादिनः कञ्चित् सज्जनं मारितवन्तः। अहं तद् दृष्ट्वा सर्वं वृत्तान्तम् आरक्षकप्रमुखं निवेदितवान्। सः आरक्षकप्रमुखः भवानेव आतङ्कवादी इति उक्त्वा मां कारागृहं प्रेषितवान्। अहम् इदानीमपि कारागृहे एव अस्मि, अतः तस्मै दण्डनं दातव्यम् इति। न्यायाधीशः तम् आरक्षकप्रमुखम् आहूय उक्तवान् यत् भवतः कारणतः एव एतस्य परिवारस्य एतादृशी स्थितिः जाता, भवतः एव दण्डनम् उचितम् इति। तदा आरक्षकः वदति, क्षम्यतां श्रीमन्, अहं केवलं तं गृहीत्वा अत्र आनीतवान्, परन्तु तस्य आजीवनं कारागृहवासरूपं दण्डनं भवता एव दत्तम् आसीत्, अतः भवान् एव इति। एतत् श्रुत्वा न्यायाधीशः अन्ये च स्तब्धाः अभवन्।